ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಈ ಅಮಾವಾಸ್ಯೆ ವರ್ಷಕ್ಕೆ ಒಮ್ಮೆ ಬರ್ತದೆ. ಹೇಗೆ ಸಂಕಷ್ಟಿ ಮಂಗಳವಾರ ಬಂದರೆ ವಿಶೇಷವೋ ಅದೇ ರೀತಿ ಅಮಾವಾಸ್ಯೆ ಸೋಮವಾರ ಬಂದರೆ ಅದು ವಿಶೇಷವಾಗಿರ್ತದೆ. ಈ ಅಮಾವಾಸ್ಯೆಯ ಹೆಸರು ಸೋಮಾವತಿ ಅಮಾವಾಸ್ಯೆ. ಇವತ್ತು ಏನೇನು ಮಾಡಿದರೆ ನಮಗೆ ಒಳ್ಳೆಯದಾಗ್ತದೆ ಅಂತ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ನಾವು ಇಂದು ಈ ವಿಶೇಷ ಮಂತ್ರವನ್ನು ಕೇಳಿದರೆ ಏನೇನು ಫಲ ಸಿಗ್ತದೆ ಅಂತ ತಿಳ್ಕೊಳ್ಳುವ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ನಂಬಿಕೆ ಮತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದರೆ ಸಾವಿರಾರು ತೀರ್ಥ ಸ್ನಾನ ಮಾಡಿದ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ, ಪಿತೃದೋಷ ನಾಶವಾಗ್ತದೆ, ದುಷ್ಟಶಕ್ತಿಯಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಮತ್ತು ಮನೆಯಲ್ಲಿ ಯಾವುದಾದರೂ ದುಷ್ಟಶಕ್ತಿ ಇದ್ದರೆ ಅದು ನಾಶವಾಗ್ತದೆ, ಇಚ್ಛಿತ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಬೇಗ ಎದ್ದು ಸ್ನಾನ ಮಾಡುವ ನೀರಿಗೆ ಗಂಗಾಜಲ ಅಥವಾ ತುಳಸಿಯ ನೀರು ಹಾಕಿ ಸ್ನಾನ ಮಾಡಿ. ನಂತರ ಸೂರ್ಯದೇವರಿಗೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮ ಹಾಗೂ ಅಕ್ಷತೆ ಮಿಶ್ರಿತ ಜಲವನ್ನು ಅರ್ಪಿಸಿ. ಆಮೇಲೆ ತುಳಸಿ ದೇವಿಗೆ ತುಪ್ಪದ ದೀಪ ಹಚ್ಚಿ. ನಂತರ ನಿಮ್ಮ ಪಿತ್ರರ ಫೋಟೋದ ಎದುರಿಗೆ ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ. ಆ ದೀಪವನ್ನು ಅವರ ಬಲಗಡೆ ಇಟ್ಟು ಅವರಲ್ಲಿ ಮನೆಯ ಹಾಗೂ ಜೀವನದ ಸುಖ ಸಮೃದ್ಧಿಗೋಸ್ಕರ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ. ನಂತರ ಶಿವದೇವರಿಗೆ ಸಂಪಿಗೆ ಅಥವಾ ಮಲ್ಲಿಗೆ ಹೂವು ಇಟ್ಟು ಗಂಧ, ಅರಶಿನ ಹಚ್ಚಿ ಅಗರಬತ್ತಿ ಇಟ್ಟು ಆರತಿ ಮಾಡಿ. ಇವತ್ತು ಗೋಮಾತೆಗೆ ಮೊಸರನ್ನು ತಿನ್ನಿಸಿದ್ರೆ ಮಾನಸಿಕ ಶಾಂತಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಪುಣ್ಯವು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವಕ್ಕೆ ಇವತ್ತು ತುಳಸಿ ಮಾತೆಗೆ 108 ಪ್ರದಕ್ಷಿಣೆಯನ್ನು ಹಾಕಿ. ಇವತ್ತು ಶಿವದೇವರ ದೇವಾಲಯಕ್ಕೆ ಹೋಗಿ ಎಳ್ಳೆಣ್ಣೆಯ ದೀಪ ಹಚ್ಚಿದ್ರೆ ಗ್ರಹದೋಷ ಪರಿಹಾರವಾಗ್ತದೆ. ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗ್ಲಿಕ್ಕಾಗದಿದ್ರೆ ಮನೆಯಲ್ಲಿ ಶಿವದೇವರ ಫೋಟೋದ ಎದುರಿಗೆ ಎಳ್ಳೆಣ್ಣೆಯ ದೀಪ ಹಚ್ಚಿ ದೇವರ ಬಲಗಡೆಯಲ್ಲಿ ಈ ದೀಪವನ್ನು ಇಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಜಗನ್ನಾಥ ದೇವರ ಇನ್ನೊಂದು ಹೆಸರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ನಾಗವೇಣಿ ಈಶ್ವರ್. ನಾಗವೇಣಿಯವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ನಂಬಿಕೆ ಹಾಗೂ ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಇವರಲ್ಲಿ ಯಾರು ಶಿವದೇವರ ಗುರುರೂಪ? A Dakshinamurthy, B Shankara, C Neelakantha, D Chandrashekhara. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸೋಮಾವತಿ ಅಮಾವಾಸ್ಯೆ ವಿಶೇಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ನೀಲಕಂಠ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ಓಂ ನಮೋ ಭಗವತೆ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ಮಹ್ಯಂ ಮೇಧಾ ಪ್ರಯಚ್ಛ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ನೀಲಕಂಠಾಯ. ಓಂ ನಮಃ ಶಿವಾಯ. ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय। ॐ नमः शिवाय। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधा प्रयच्छ स्वाहा। ॐ नमो नीलकण्ठाय।